हरि ओम आशो शीशानो बृखभो नभीमो घना घनः शोभाणश्चरेखाणीनां संग्रन्दनो निमिख एकवीरः शतग्नो सेना अजयत्साकमिन्द्रः संग्रन्दनेन निमिखेण जिष्णुना जुत्कारेण दुश्चवनेन जिष्णुना आदिन्द्रेण जयत तच्छहदवञ्जुधो नर इकुहस्तेन वृषणा स इकुहस्तैः स निखङ्गिभिर्वाशी सद्गो धृष्टा स युध इन्द्रो गणेन सद्गो सृष्टादित्सोमपाबाहो शर्धुगराधन्वापरतीताभिरस्ता बृहस्पते परिदीया रथेन रक्षो हामितरम् अबबाधमानः प्रभञ्जन् सेनाः प्रमृणो जुधा जयन्न समाकमेद्य वितारथानां बलविन्यायस्थवीरः प्रवीरः सहसवान्नवाजी सहमान उग्रः अभिवीरो अभिसतवासहोजा चैत्रमिन्द्ररथमादिष्ठगोवित गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमजमपरमृणन्तमोजस किमग्नो स जाता अनुवीरगिधवमिन्द्रग्नो सखायो अनुसग्नोरभधवम् अभिगोत्राणि सहसागाहमानो दयोवीरः शतमण्योरिन्द्रः दुश्चवनः प्रीतनाघाढयुधियोऽस्माकग्नोसेना अवतु परयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जदन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वकरम् इन्द्रस्य वृषणो वरुणस्य राज्ञ आदित्यानां मरुदाग्नुशरथ उगरम् महामनसां भुवनस्य वानां घोघो देवानां जयतामुदस्थात् उद्धारिधाय मघवन्नायुधानुत्सत्वनां मामकानां मनाग्नुषे उद्वृत्रहन्नवाजीनां वाजीनान्युदरथानां जयतां जन्तु घोखाः अस्माकमिन्द्राः साम्रेते हुध्वजे ख्वसमाकञ्जा इखावस्ता जायन्तु अस्माकं वीरा उत्तारे भवन्त्वसम उदेवा अवताः वेखु अमीघाय चित्तं प्रतिलो भयन् ग्रेहाणाङ्गानपवे परेहि अभिपरेहि निर्दहृत्सुशोकैरन्धेन मितरास्तमसा सचन्तां मो अवसृष्टा परा पदशरव्ये ब्रह्मसद्गुंशिते गच्छामितरान् प्रापदीय स्वमामीखाङ्कञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः शर्मदिच्छतु उग्रावः सन्तु वाहवो न दृह्या जथा सथ
असौजासेनामरुतः परेखामभियैति न ओजसा स्पर्धमाना तां गोहततमसापव्रतेन जथामि अन्यो अन्यन्न जानन्न जतरबाणाः सम्पतन्ति कुमारविशिखा इव तन्न इन्द्रो बृहस्पतिरादितिः शर्मादच्छतु विश्वाः शर्मादच्छतु मार्माणि देवार्माणाच्छादयामि सोमस्तवा राजामृतेनानुमस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्तवानु देवा मदन्तु हरिः ॐ।